ॐ मङ्गलं भगवान् शम्भो मङ्गलं वृषभध्वज मङ्गलं पार्वतीनाथ मङ्गलायतनो हरः। ॐ श्रीगणेशाय नमः। भगवते श्रीसाम्ब सदाशिवाय नमः। अथ रुद्रीपाठः। अथ षडङ्गन्यासः। हरिः ॐ मनोजूतृजुखतामाजस्य बृहस्पतिर्जज्ञमिमं तनोत्वरिष्टं जज्ञगुं समिमं दधातु विश्वे देवासैहमादयन्तामों प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासं जह्वायव प्रवयामुज्जिहानाः प्रभानवः शिश्रते नाकमच्छ। ॐ शीर्षे स्वाहा। ॐ मूर्धानं दिवो वरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः। ॐ शिखायै वसट। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुम। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् सम्बाहुभ्यां धमतिशम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय पौषट। ॐ मानस्तोकेतनये मानयायुखिमानो गोखुमानो अश्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। अथ ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुत्वमरगणैर्व्याघ्रकृतिं वशानं विश्ववाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। भगवते श्रीसाम्ब सदाशिवाय नमः। हर हर महादेव। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुप्पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च छन्दः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दसयावृतः सह प्रमारेखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरा अनुवालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैव इति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः जदपूर्वं जक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजु गुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वा निवजन्मनुख्याने नीयते भीषुभिर्वार्जिन इव
हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वा त्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्ये नातिरोहति एतावानस्य महिमातो ज्ञायास्य पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोषेहा भवत्पुनः ततो विख्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वभूतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वभूतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च जे यत्पुरुषं व्यदधुः कतिधाव्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्मयिखाण सर्वलोकमयिखाण। हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः
जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिशन्ताभिचाकसीः जामिखुं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रितां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना अशत अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयः सर्वाश्च जातु धान्योद्धराचीः पराशुभ असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुंहेड ईमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम्म जाश्च ते हस्तैखवः पराता भगवोपप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वत्वस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् मृणुक्तु विश्वतः अथौज इखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुदे निशीर्यशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्ष्यन्तमुतमान उक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तो केतनये मान आयुखिमानो गोखुमानो वस्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्ह विखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ वयगुं सोमव्रते तव मनस्तनो कुबिभ्रतः प्रजावन्तः सचेमहि एकत्ते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैखते रुद्रभाग आखुस्ते पशुः अवरुद्रमदीमजवदेवं त्र्यम्बकम् जथानो वस्य संस्करद्यथानः श्रेयसंस्करद्यथानो व्यवसाययात् भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेखाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनाद्दितो मुक्षीयमामुतः एतत्ते रुद्रा वसन्तेन परो मूजवतोतिः अवदत धन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कश्यपस्य त्रायुखम् जद्देवे कुत्र्यायुखं तन्नो अस्तु त्रायुखं शिवो नामा शिशुवधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्त्ययाम्यायुखे नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये शाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वातितृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्ठया वृता
कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिखुणः सखीनां मविता चरित्रिणां सतं भवास्योतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारात हव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमाश्रुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथविनो भवानिक्षरा निवेशनी गच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः हुसतीरिव मातरः तस्मा अरङ्गमामवो जस्य छयाय जिन्वथ आपो जनजथाचनः द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुं हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते द्रिगुं हमा जोक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्यासं नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टि यञ्च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः सतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पप्रभाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्थो विष्णोः शूरशि विष्णोर्ध्रुवोषि वैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्
ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ शिवो नामा शिशुवधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रन्तन्नयासुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः शामा शान्तिरेधि ॐ सर्वेखां वा एकवेदाना गुंरसो यस्साम सर्वेखाम् एवैनमेतद्वेदाना गुंरसेनाभिखिञ्चति हरिः ॐ मनोजूतृजुखतामाजस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्टं जज्ञगुं समिमं दधातु विश्वे देवासैहमादयन्तामों प्रतिष्ठ ॐ हृदयाय नमः ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम् जह्वा इव प्रवयामुज्जिहानाः प्रभानवः शिस्रते नाकमच्छ ॐ शिरसे स्वाहा ॐ मूर्धानन्दिवो वरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः ॐ शिखायै वसट ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु ॐ कवचाय हुम ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् सम्बाहुभ्यान्धमतिशम्पतत्रैर्द्यावा भूमि जनयन् देव एकः ॐ नेत्रत्रयाय पौषट ॐ मानस्तोकेतनये मानयायुखिमानो गोखुमानो अश्वे खुरीरिखः मानो वीरानिद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ अस्त्राय फट् अथ ध्यानम् ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परसुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुत्वमरगणैर्व्याघ्रकृतिं वशानं विश्ववाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते श्रीसाम्ब सदाशिवाय नमः। हर हर महादेव। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च छछन्दाः सूचिभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दसयावृतः सह प्रमारेखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरा अनुवालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैव इति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः जदपूर्वं जक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं
येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजु गुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वा निवजन्मनुख्याने नीयते भीषुभिर्वार्जिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखापुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्ये नातिरोहति एतावानस्य महिमातो ज्ञायास्य पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोषेहा भवत्पुनः ततो विख्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्ष्यन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च जे यत्पुरुखं व्यदधुः कतिधाव्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्मयिखाण सर्वलोकं मयिखाण
हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिशन्ताभिचाकसीः जामिखुं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रितां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना अशत अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयः सर्वाश्च जातु धान्योद्धराचिः पराशुभ असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुंहेड ईमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्जाम्म जाश्च ते हस्त इखवः पराता भगवोपप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वत्वस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् मृणुक्तु विश्वतः अथौज इखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्ष्यन्तमुत मान उक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तो केतनये मान आयुखिमानो गोखुमानो वस्वे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्ह विखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ वयगुं सोमव्रते तव मनस्तनूखु बिभ्रतः प्रजावन्तः सचेमहि एकत्ते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैखते रुद्रभाग आखुस्ते पशुः अवरुद्रमदीमजवदेवं त्र्यम्बकम् जथानो वस्य संस्करद्यथानः श्रेयसंस्करद्यथानो व्यवसाययात् भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेखाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनाद्दितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवतत धन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपश्य त्रायुखम् जद्देवे कुत्र्यायुखं तन्नो अस्तु त्रायुखम् शिवो नामा शिशुवधितिस्ते पिता नमस्ते अस्तु मामा हि गुंसीः निवर्त्ययाम्यायुखे नाद्याय प्रजननाय स्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये शाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वातितृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्
कयानश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिखुणः सखीनां मविता चरित्रिणां सतं भवास्योतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमाश्रुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथविनो भवानिक्षरा निवेशनी जच्छानः सर्मसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो जस्य छयाय जिन्वथ आपो जनजथाचनः द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुं हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते द्रिगुं हमा जोक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्यासं नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः सतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमशि विष्णोः विष्णप्थेस्थो विष्णोः शूरशि विष्णोर्ध्रुवोषि वैष्णवमशि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्
ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ शिवो नामा शिशुवधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रन्तन्नयासुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः शामा शान्तिरेधि ॐ सर्वेखां वा एकवेदाना गुंरसो यस्साम सर्वेखाम् एवैनमेतद्वेदाना गुंरसेनाभिखिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टसुशान्तिर्भवतु यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर अनेन कृतेन श्री रुद्राभिषेककर्मणा श्री भवानी शंकर महारुद्रः प्रीयतां न मम ॐ श्री सांब सदा शिवार्पणमस्तु ॐ श्री हरेश्वराय नमः ॐ